श्रीमदप्पणाचार्यकृत श्रीराघवेन्द्रमङ्गलाष्टकम्। श्रीमद्रामपदारविन्दमधुपः श्रीमध्ववंशाधिपः सच्छिष्योडुगणोडुपस्थितजगद्गीर्वाण सत्पादपः अत्यर्थम् मनसा कृताच्युतजपः पापान्धकारातपः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवम् मङ्गलम्। कर्मन्दीन्द्रसुधीन्द्रसद्गुरुकराम्भोजोद्भवः सन्ततम् राज्यध्यानवशीकृताखिल जगद्वास्तव्य लक्ष्मीधवः सच्छास्त्रातिविदूषकाखिलमृषा वादीभकण्ठीरवः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवम् मङ्गलम्। सालङ्कारककाव्यनाटककला काणादपातञ्जला त्रय्यर्थस्मृतिजैमिनीय कविता सङ्गीतपारङ्गतः विप्रक्षत्रविडङ्घ्रिजातिमुखरानेकप्रजासेवितः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवम् मङ्गलम्। रङ्गोत्तुङ्गतरङ्गमङ्गलकर श्रीतुङ्गभद्रातट प्रत्यस्थद्विजपुङ्गवालयलसन् मन्त्रालयाख्ये पुरे नव्येन्द्रोपलनीलभव्यकर सद्वृन्दावनान्तर्गतः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवम् मङ्गलम्। विद्वद्राजशिरः किरीटखचिता नर्घ्योरुरत्नप्रभा राघाघौघः पादुकद्वयचरः पद्माक्षमालाधरः भास्वद्दण्डकमण्डलोज्ज्वलकरा रक्ताम्बराडम्बरः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवम् मङ्गलम्। यद्वृन्दावनसप्रदक्षिणनमस्काराभिषेकस्तुति ध्यानाराधनमुद्विलेपनमुखानेकोपचारां सदा कारङ्कारमभिप्रयान्ति चतुरो लोकाः पुमर्थान् सदा श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवम् मङ्गलम्। वेदव्यासमुनीशमध्वयतिराट् टीकार्यवाक्यामृतम् ज्ञात्वाद्वैतमतम् हलाहलसमम् त्यक्त्वा समाख्याप्तये सङ्ख्यावत्सुखदाम् दशोपनिषदाम् व्याख्याम् समाख्यन् मुदा श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवम् मङ्गलम्। श्रीमद्वैष्णवलोकपालकगुरुः श्रीमत्परिव्राट्भरुः शास्त्रे देवगुरुश्रितामरतरुः प्रत्यूहगोत्रस्वरुः चेतोतीतशिरुस्तथाजितवरुः सत्सौख्यसम्पत्तरुः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्याद्ध्रुवम् मङ्गलम्। यः सन्ध्यास्वनिशम् गुरोर्व्रतिपतेः सन्मङ्गलस्याष्टकम् सद्यः पापहरम् स्वसेवि विदुषाम् भक्त्यैव बाभाषितम् भक्त्या व्यक्तिषु सम्पदम् शुभपदम् दीर्घायुरारोग्यकम् कीर्तिम् पुत्रकलत्रबान्धव सुहृन्मूर्तिः प्रयाति ध्रुवम्। इति श्रीमदप्पणाचार्य विरचितम् श्रीराघवेन्द्र गुरुमङ्गलाष्टकम्।